श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चतुर्विंशः सर्गः। रामो लंकां वीक्ष्य प्रशस्य स्वसेनां व्यूह्य पूर्वं बद्धं शुकं मोचयामास स तु रावणमुपागम्य रामबलं कथयामास। तेन क्रुद्धः पौलत्स्यः स्वपराक्रमं सगर्वं कथयति। सा वीरसमिति राज्ञा विरराज व्यवस्थिता शशिना शुभ नक्षत्र पौर्णमासीव शारदी प्रचचाल च वेगेन वस्ता चैव वसुन्धरा पीड्यमाना बलौगेन तेन सागर वर्चसा तत शुश्रुवुराकृष्टं लंकायां काननौकसः बेरी मृदंग संगुष्टं तुमुलं लोमहर्षणं बेरी मृदंग संगुष्टं तुमुलं लोमहर्षणं बभूवुस्तेन घोषेण संहृष्टा हरियूतपाः अमृष्यमाणास्तद्दोषं विनेदुर्घोषमवत्तरम् राक्षसास्तत्प्लवङ्गानां शुश्रुवुस्तेऽपि गर्जितं नर्दतामिव दृप्तानां मेघानामम्बरे स्वनम्। दृष्ट्वा दाशरथीर्लङ्कां चित्रध्वज पताकिनीं जगाम मनसा सीतां दूयमानेन चेतसा अत्र सा मृगशा वाक्षी रावणेनोपरुध्यते अभिभूता ग्रहेणेव लोहिताङ्गेन रोहिणी दीर्घमुष्णं च निःश्वस्य समुद्वीक्ष्य च लक्ष्मणम् उवाच वचनं वीरस् तत्कालाहितमात्मनः अलिकन्तीमिवाकाशमुत्थितां पश्य लक्ष्मण मनसेव कृतां लङ्कां न नगाग्रे विश्वकर्मणां विमानैर्बहुभिर्लङ्का संकीर्णा रचिता पुरा विष्णोः पदमिवाकाशम् आच्छादितं पाण्डुभिर्धनैः पुष्पितैः शोभिता लङ्का वनैश्चित्ररथोपमैः नानापतक संगुष्ठ फलपुष्पोपगैः शुभैः पश्यमत्तद्विहङ्गानि प्रलीन भ्रमराणि च कोकिला कुलकण्डानि दोधवीति शिवो निलः कोकिला कुलकण्डानि दोधवीति शिवो निलः। इति दाशरथि रामो लक्ष्मणं समभाषत बलं च तत्र विभजन् शास्त्रदृष्टेण कर्मणा शशास कपिसेनां तां बलादादाय वीर्यवान् अङ्गदसह नीलेन तिष्ठे दुरसि दुर्जयः अङ्गदसह नीलेन तिष्ठे दुरसि दुर्जयः तिष्ठे द्वानरवाहिन्या वानरैगसमावृतः आश्रितो दक्षिणं पार्श्वं वृषभो नाम वानरः गन्धहस्तीव दुर्दर्शस् तरस्वी गन्धमादनः तिष्ठे द्वानरवाहिन्या सव्यं पक्षमधिष्ठितः मूर्ध्नि स्थास्याम्यहं यत्तो लक्ष्मणेन समन्वितः जाम्बवां वांशसुषेणश्च वेगदर्शी च वानरः वृक्षमुख्या महात्मानः कुक्षिं रक्षन्तु ते त्रयः जगनं कपिसेनाया कपिराजोऽभिरक्षतु यश्चार्धमिव लोकस्य प्रचेतास्तेजसावृतः सुविभक्तमहाव्यूह महावानररक्षिता अनीकिनो विभवौ यथा द्यौहि साभ्र संप्लवाः
प्रगृह्य गिरिशृङ्गाणि महत शमहीरुहान् असे दुर्वानरालङ्कां मिमर्दयिषतो इषवोरणे शिखरैर्विकिरामैणां लङ्कामुष्टिभिरेव वा इति स्म दधिरे सर्वे मनांसि हरिपुङ्गवाः। ततो रामो महातेज सुग्रीवमिदमब्रवीत् सुविभक्तानि सैन्यानि शुकयेष विमुच्यतां रामस्य तु वच श्रुत्वा वानरेन्द्रो महाबलः मोचयामास तं दूतं शुकं रामस्य शासनात् मोचितो रामवाक्येण वानरैश्च निपीडितः शुकः परमसन्त्रस्तो रक्षोदिप मुपागमत् रावण प्रहसन्नेव शुकं वाक्यमुवाचः किमिमौ ते सितौ पक्षौ लूनपक्षश्च दृश्यसे किच्छिन्नानेकचित्तानां तेषां त्वं वशमागतः ततः स भयसंविघ्नैः तेन राज्ञापि वोचोदितः वचनं प्रत्युवाचेदं राक्षसाधिपसुमुत्तमं सागरस्थो योत्तरे तीरे ब्रुवं ते वचनं तथा यथा सन्देशमक्लिष्टं सान्त्वयन् श्लक्ष्णया गिरां क्रुद्धैस्तैरहमुत्प्लुत्य दृष्टमात्रप्लवङ्गमैः गृहीतोऽस्मपि अस्म्यपि चारब्धो हन्तुं लोप्तुं च मुष्टिभिः न ते सम्भाषितुं शक्या सम्पन्नोऽत्र न विद्यते प्रकृत्या कोपना तीक्ष्णा वानर राक्षसाधिप स च हन्ता विराधस्य कबन्धस्य खरस्य च सुग्रीवसहितो रामः सीताया पदमागतः सकृत्वा सागरे सेतुं तीर्त्वा च लवनोदधिम् एष रक्षांसि निर्धूय धन्वी तिष्ठति राघवः वृक्षवानरसङ्गानामनीकानि सहस्रशः गिरिमेघ निकाशानां छादयन्ति वसुन्धरां राक्षसानां बलौधस्य वानरेन्द्रबलस्य च नैतयोर्विद्यते सन्धिर्देवदानवयोरिव पुरा प्राकारमायान्ति क्षिप्रमेककरं मेकतरं कुरु सीतां चास्मै प्रयच्छाशु युद्धं वापि प्रदीयतां शुकस्य वचनं श्रुत्वा रावणो वाक्यमब्रवीत् रोषसंरक्तनयनो निर्दहन्निव चक्षुषा यदि मां प्रतियुध्य युध्येरन् देवगन्धर्वदानवाः नैव सीतां प्रदास्यामि सर्वलोकभयादपि कदा समभिधावन्ति मामका राघवं शराः वसन्ते पुष्पितं मत्ता भ्रमरा इव पादपं कदा शोणितदिग्धाङ्गं दीप्तैकार्मुकविच्युतैः शरैरादीपयिष्यामि उल्काभिरिव कुञ्जरं तच्छास्य बलमादास्ये बलेन महता वृतः ज्योतिषामिव सर्वेषां प्रभामुद्यन्ति दिवाकरः सागरस्येव मे वेगो मारुतस्येव मे बलं न च दाशरथिर्वेद तेन मां योद्धुमिच्छसि योद्धुमिच्छति न च दाशरथिर्वेद तेन मां योद्धुमिच्छति न मे तु नीशयान् बाणान् सविषानिव पन्नगान् रामः पश्यति सङ्ग्रामे तेन मां योद्धुमिच्छति न जानाति पुरा वीर्यं मम युद्धे स राघवः मम चापमयीं वीणां शरकोणैः प्रवादितां ज्याशब्दतुमुलां घोराम आर्तगीतमहास्वनां नाराचतलसन्नादां नदीमहितवाहिनीम् अवगाह्य महारङ्गं वादयिष्याम्यहं रणे
नवासनेनापि नवासवेनापि सहस्रचक्षुषा युद्धेऽस्मि शक्यो वरुणेन वा स्वयं यमेन वा दर्शयितुं शराग्निना महाहवे वैश्रवणेन वा स्वयम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुर्विंशः सर्गः।